श्रीललिताम्बिकायै नमः। श्रीललितापञ्चरत्नप्रातस्मरणम्। प्रातस्मरामि ललितावदनारविन्दम् बिम्बाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं भृगुमरोज्ज्वलकालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीम् रक्ताङ्गुलीय रसरङ्गुलिपल्लवाढ्यं माणिक्यहेमवलथाङ्गदशोभमानां पुण्ड्रेषु पापकुसुमेषु सुनीरदपानां प्रातर्नमामि ललिताचरणारविन्दं भक्तेष्टदाननिरतं भवसिन्धुपूतं पदमासनादिसुरनायकपूजनीयम् पदमाङ्कुशध्वजसुदर्शलोचनाढ्यां प्रातस्तुवे परशिवां ललितां भवानीं त्रयन्दवेद्यविभवां करुणानवद्यां विश्वस्य सृष्टिविलयं स्थितिहेतुभूतां विश्वेश्वरीं निगमवां मनसातिदूरां प्रातर्वदामि ललिते तव पुण्यनामम् कामेश्वरेणि कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति यश्लोकपञ्चकमिरं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटति प्रसन्ना विद्याश्रियं विमलसौख्यमनन्तकीर्तिम् श्रीमच्छङ्कराचार्यविरचितं ललितापञ्चरत्नप्रातस्मरणं ललिताम्बिकार्पणमस्तु।